खड्गं चक्रगदेषु चापपरिखाच्छूलं भुसुण्डिं शिरः शङ्खं सन्दधतिं करस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोष्वपि ते हरो कमलजो हन्तुं मधुं कैटभम् अक्षस्सकपरशृङ्गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च ददतिं हस्तः प्रसन्नाननां सेवे शैरिभिमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकं हस्ताब्जैर्दधतिं घनान्तविलसाक्षीतां सुतुल्यप्रभाम् गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। माँ भगवत्यै नमः। माँ भुवनेश्वर्यै नमः। भगवती कुलदेव्यै नमः। माँ कालिकाय नमः। माँ लक्ष्म्यै नमः। माँ सरस्वत्यै नमः। अथ श्रीदिव्याथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्थुः काशीत्वं महादेवीति सा ब्रवीत अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं चाशून्यं च अहमानन्दानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहं वेदोऽहं विद्याहं विद्याहं अजाहं न जाहं अधश्चोर्वं च त्र्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणा उभो बिभर्मि अहमिन्दाग्नि अहमश्विना उभो अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माण्डमुत्प्रजापतिं दधामि अहं ददामि द्रविणं हविष्मते सुप्राप्ये यजमानाय शृण्वते अहं राष्ट्रेशं मणिवसूनां चिकितुषी प्रथमा यज्ञियानाम् अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणता स्मतां तामाग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्या महेश्वरान्याश्रये ते नमः देवीं वाचं जनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जं दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्तये च धीमहि तन्नो देवी प्रचोदयात् अदितिर्यजनिष्ठ दक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहासा मातृष्वाभ्रमिन्द्रः पुनर्गुहा सकला माया च पृच्छेषा विश्वमातादिविद्योम्मा ऐसा आत्मशक्तिः ऐसा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा ऐसा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातर्ष्मान् पाहि सर्वतः शेषाष्टो वसवः शैशैकारसरुद्राः शेषा द्वादशादित्याः शेषा विश्वे देवाः सोमपा असोमपाश्च
शेषा यातु धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शेषा शत्रुरजस्तमांसि शेषा ब्रह्मविष्णुरुद्ररूपिणी शेषा प्रजापतीन्द्रमणवः शेषा ग्रहनक्षत्रज्योतिंसि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यम् पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां विअधिकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं दिव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानम्बुराशयः वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वां श्रोत्रबिन्दुसंयुक्तश्चातृतीयकः नारायणेन सम्मिश्रो वायुश्चाधर्युकततः विजये नवानपूर्णः स्यान्महदानन्ददायकः हृतपुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवस्नां भक्तकामदुहां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते यज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकेव सर्वत्र वर्तते तस्मादुच्यते एका एकेव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते यज्ञयानन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः पर्तनं नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसाराणतारिणीम् इदम् अथर्वशीर्षं योधीते स पञ्चाथर्वशीर्ष जपफलमाप्नोति इदमथर्वशीर्षं ज्ञात्वा योर्जां स्थापयति शतलक्षं प्रजपत्वापि शोचासिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः 10-12 पठेद् यस्तु सद्यः पापैः प्रमुच्यते महादुर्गानि तरति महादेव्याः प्रसादतः सायं ध्यानो दिवसकृतं पापं नाशयति प्रातर्ध्यानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमास्मिन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत्। ॐ तत्सत् भगवत्यार्पणमस्तु।